संसदि प्रवर्तमाने गतिरोधे मुख्यं विधायि कार्यं सूचीबद्धं। पक्ष विपक्षयोः आरोप प्रत्यारोपक्रमः प्रवर्तते। सत्यपि कोलाहले ह्यः ऐषमः केन्द्रीय आयव्ययपत्रकम् अथ वित्त विधेयकम् अभिस्वीकृतम्। राष्ट्रपतेः पश्चिमबंगाल प्रवासस्य द्वितीय दिने अद्य गमिष्यति बेलूरुमठम्। विश्वभारत्याः वार्षिक दीक्षान्ते अपि करिष्यति सहभागिताम्। भारतस्य G20 अध्यक्षतायाः अन्तर्गतं व्यापार निवेश कार्य समूहस्य प्रथमा मन्त्रणा मुम्बई महानगरे। वैश्विक व्यापारे निवेशे च गतिम् आनेतुं भविष्यति चर्चा। तत्रैव विशाखापत्तने द्वितीयायाम् आधारभूत कार्यकारी समूहस्य मन्त्रणायां समग्र विकास लक्ष्यावाप्तये प्रदास्यते बलम्। सर्वे सदस्य देशाः सामूहिक सहभागितायां करिष्यन्ति विचारम्। इस्राएल देशस्य प्रधानमन्त्री बेंजामिन नेतान्याहू राष्ट्रव्यापी विरोधानन्तरम् आगामिनं संसत् सत्रं यावत् नियोजित न्यायपालिका परिष्कारं स्थगयितुं सहमतिम् अभिव्यक्तवान्। देशस्य प्रमुख व्यापारी संघेन विरोध प्रदर्शनं प्रतिस्वीकर्तुम् उद्घोषितम्। अमेरिकया च कृतम् एतस्य स्वागतम्। युवा भारोत्तोलन स्पर्धा श्रृंखलायां भारतीय क्रीडकैः कृता पदकवृष्टिः। प्रतियोगितायाः द्वितीये दिने भारोत्तोलक क्रीडकैः जितानि 9 पदकानि। अभिवादये, अहमस्मि गवीश द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः। संसदि प्रवर्तमाने गतिरोधमध्ये अद्य द्वयोः सदनयोः महत्त्वपूर्णानि विधायि कार्याणि सूचीबद्धानि सन्ति। लोकसभायाम् अद्य ऐषमः विधेयकत्रयम् अभ्युपगमनार्थं सूचीबद्धमस्ति। तावत् राज्यसभायामपि महत्त्वपूर्णं संविधानसम्बद्धं विधेयकद्वयं सूचीबद्धम् अस्ति। अत्रान्तरे पक्षं विपक्षं चान्तरा आरोप प्रत्यारोप स्थितिः जायमाना अस्ति। गतदिने अपि द्वयोः सदनयोः कोलाहलाचारः दृष्टिङ्गतः। विभिन्नेषु प्रकरणेषु सत्तापक्षविपक्षयोः सदस्यैः कृतेन कोलाहलकारणेन सदनयोः कार्यजातं स्थगितम्। अत्रान्तरे कोलाहलमध्ये एव राज्यसभाद्वारा प्रेषितेन संशोधनेन समं वित्तविधेयकं पारितम्। एतेन सममेव संसदः ऐषमः वित्तीयम् आयव्ययपत्रकम् अभ्युपगतम्। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः द्विदिनात्मकीं यात्राम् उद्दिश्य गतदिने पश्चिमबंगालं प्राप्ता। यात्रायाः द्वितीये दिने अद्य राष्ट्रपतिवर्या वेल्लूरुमठं गमिष्यति। सममेव कोलकातायां यूको बैंकस्य 80 वर्षपूर्तिम् अवलम्ब्य आयोजयिष्यमाणे समारोहे अपि उपस्थास्यति। अत्रान्तरे राष्ट्रपतिवर्या बीरभूम जनपदे विश्वभारती विश्वविद्यालयस्य वार्षिक दीक्षान्त समारोहे सम्मिलिता भविष्यति। इतः पूर्वं गतदिने राष्ट्रपतिवर्या मध्य कोलकाता नगरे नेताजी इंडोर स्टेडियम इति क्रीडाङ्गणे राज्यप्रशासनेन आयोजिते नागरिक सम्मेलने सहभागं कृतवती। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः जोरासाङ्को इत्यत्र गुरुदेवस्य रवीन्द्रनाथ टैगोर वर्यस्य अथ नेताजी सुभाषचन्द्र बोसस्य पैतृकावासमपि गतवती। राष्ट्रपतिना तत्र श्रद्धाञ्जलिः अपि समर्पितः। प्रधानमन्त्री नरेन्द्र मोदी अद्य दिल्ल्यां भाजपेति दलस्य नूतनस्य आवासीय परिसरस्य अथ च सभागृहस्य उद्घाटनं करिष्यति। एषः परिसरः सभागृहं च भाजपा मुख्यालयस्य पुरतः निर्मितमस्ति, यस्य प्रयोगः दलीयोपवेशनार्थं प्रचारादिकार्यार्थं च करिष्यते। एतेन सह एव प्रधानमन्त्री दिल्ली प्रदेशस्य भाजपा कार्यालयस्य भूमिपूजन कार्यक्रमे अपि सम्मिलितः भविष्यति। ध्यातव्यमस्ति, भाजपेति दलस्य दिल्ली प्रदेशस्य कार्यालयः मुख्यालयात् किञ्चिदेव दूरं निर्मास्यते। भारतस्य G20 इत्येतस्य अध्यक्षतायाः अन्तर्गतं व्यापार निवेश कार्य समूहस्य प्रथमा मन्त्रणा अद्य मुम्बई महानगरे आरप्स्यते। त्रिदिनात्मके एतस्मिन् उपवेशने G20 सदस्य देशानां शताधिकाः प्रतिनिधयः, आमन्त्रित देशाः, अन्ताराष्ट्रिय संघटनानि च वैश्विक व्यापार निवेश समेधने विमर्शं करिष्यन्ति।
वाणिज्योद्योग मंत्रालयेन कथितं यत् व्यापार वित्त विषये किञ्चन अन्ताराष्ट्रियं सम्मेलनम् आयोजयिष्यते। एतत् सम्मेलनं भारतीयेन ऋण निर्यात प्रत्याभूति निगमेन अथ आयात निर्यात वित्तकोषेण आयोज्यते। G20 इत्येतस्य अध्यक्षतायाः अन्तर्गतमेव आधारभूत कार्यकारी समूहस्य द्विदिनात्मिकी द्वितीया मन्त्रणा आन्ध्रप्रदेशस्य विशाखापट्टननगरे अद्य प्रभृति प्रारभते। मन्त्रणायाः विषयः अस्ति भविष्यत्काले नगराणां वित्तपोषणं समावेशि यथानुकूला सुदृढ़ा च। एतस्मिन् सम्मेलने भविष्ये नगर निर्माण दिशि विधीयमानस्य निवेशस्य संवर्धनम् अधिकृत्य अथ समग्र विकास लक्ष्य प्रापणार्थं विचारः करिष्यते, यत्र सदस्य देशाः निजानुभवान् प्रकटयिष्यन्ति। अत्रान्तरे सामूहिक सहभागिता विषयः अपि चर्चिष्यते। एतस्मिन् च प्रकरणे विशाखापट्टनस्थले केन्द्रीय राज्यमन्त्री राजीव चन्द्रशेखरः किञ्चन वार्ताहर सम्मेलनं सम्बोधयिष्यति। पर्यावरण जलवायु कार्य समूहस्य द्वितीयम् उपवेशनं गान्धीनगरे प्रवर्तते। उपवेशने सदस्य देशैः जल संसाधन प्रबन्धनार्थं श्रेष्ठ पद्धति विषये प्रस्तुतिः कृता। एतस्मिन् आयोजने 30 देशानां नैकेषाम् अन्ताराष्ट्रिय संघटनानां च प्रतिनिधयः सहभागितां कुर्वन्तः सन्ति, येषु आमन्त्रित देशानां 11 अथ च अन्ताराष्ट्रिय संघटनानां 14 प्रतिनिधयः सम्मिलिताः सन्ति। देशे कोरोना महामार्याः दुष्प्रभावः पुनरेकदा द्रुतगत्या दृष्टिपथमायाति। महामार्याः विवर्धमानानि प्रकरणानि दृष्ट्वा राजधानीं दिल्लीं समेत्य देशस्य अन्येषु अपि चिकित्सालयेषु कोरोना प्रबन्धनाय सज्जताः समारब्धाः सन्ति। दिल्ल्याः सफदरजंग चिकित्सालये कोरोना सम्बद्धाः सज्जताः पुनरेकवारं विधीयमानाः सन्ति। केन्द्रीय स्वास्थ्य सचिवः राजेश भूषणः कोरोना संक्रमणस्य प्रबंधन स्थितिं समीक्षितुं गतदिने उच्चस्तरीयां मन्त्रणां समाचरितवान्। अत्रान्तरे स्वास्थ्य सचिवेन राज्यानि परामृष्टानि यत् संक्रमणस्य नियन्त्रणाय यथावश्यकं परीक्षणादिकं कारयन्तु इति। देखिए, कोविड चूँकि ये ऐसा टाइम होता है साल का जिसमें कि सीजनल इन्फ्लुएंजा एंड वायरल डिसीजेज बढ़ती हैं, और चूँकि मौसम बदलता है, अभी रिसेंटली जो ठंड एकदम से दोबारा से रिलैप्स हुई, ठंड का बारिशें भी हुई, तो मौसम में जो एकदम तेज़ी से बदलाव आता है तो उसमें वायरल डिसीजेज बढ़ती हैं। इसी प्रकार से कोविड, इन्फ्लुएंजा, कुछ डायरियाज, ये सभी बढ़ते हैं। तो कोविड भी इसी कारण शायद बढ़ रहा है। लेकिन ये कहना कि कोविड का कोई, हम लोग ये देख रहे हैं कि कोई एपिडेमिक फॉर्म लेगा, ये शायद प्रिपेयर्डनेस हमारी है। कोविड केसेस हैं, लेकिन जो वो केसेस हैं वो इतने सिम्टोमेटिक केसेस नहीं है। और दूसरी बात ये है कि जो केसेस बढ़ रहे हैं कुछ उसमें से इंसिडेंटल भी हैं। प्रधानमंत्री श्री मोदी तादृशः नेता अस्ति यो हि खलु महतीं निर्धनता स्थितिम् अनुभूतवान्। यदापि सः भावुकः भवति सदैव स्वीयानि पुरातनदिनानि स्मरति। यदा तावत् पुरातनदिनानि स्मरति निर्धनता स्थितिं चापि अवश्यं स्मरति। तत्रत्यं पारिवारिकजीवनं, जीवनमूल्यानि चापि चर्चयति। सः विश्वसिति यत् वस्तुतः निर्धनाः एव देशे परिवर्तनस्य, संस्कृतेः च प्रतीकभूताः सन्ति। षोडशोत्तर-2000तमे वर्षे दिसंबर मासस्य 25 दिनाङ्के मन की बात कार्यक्रमे प्रधानमंत्री उक्तं तथ्यं स्वीकृतवान् आसीत्। जब जनता कष्ट झेलती है, तकलीफ झेलती है, तो कौन इंसान होगा जिसको पीड़ा ना होती हो। जितनी पीड़ा आपको होती है उतनी ही पीड़ा मुझे भी होती है। लेकिन एक उत्तम ध्येय के लिए, एक उच्च इरादे को पार करने के लिए साफ नियत के साथ जब काम होता है तो एक कष्ट के बीच, दुख के बीच, पीड़ा के बीच भी देशवासी हिम्मत के साथ डटे रहते हैं। ये लोग ही असल में एजेंट ऑफ चेंज, बदलाव के पुरोधा है।
इस्राएल देशस्य प्रधानमन्त्री बेंजामिन नेतान्याहू इत्येषः राष्ट्रव्यापि विरोधानन्तरम् आगामिनं संसत्सत्रं यावत् नियोजितन्यायपालिकापरिष्कारं स्थगयितुं सहमतिं व्यक्तवान्। बेंजामिन नेतान्याहू इत्येषः योजनामालक्ष्य द्विदिनात्मकविरोधप्रदर्शनस्य अनन्तरं घोषणामिमां कृतवान्। राष्ट्रियस्तरे प्रकाशिते स्वीये वक्तव्ये इस्राएल देशस्य प्रधानमन्त्री उक्तवान् यत् विवादास्पदप्रकरणे परिष्कारपरं निर्णयं कर्तुं सः राजनीतिकविरोधिभ्यः समयं प्रदास्यति। इस्राएल देशस्य राष्ट्रपतिः तत्रत्य प्रधानमन्त्रिणा उक्तं पदक्षेपं प्रशंसितवान्। तेन कथितं यत् स्पष्टगभीरोत्तरदायित्वपरकीयचर्चायाः एषः समयः अस्ति येन आक्रोशः अवश्यम् अल्पमितः स्यात्। संयुक्तराज्यामेरिकायाः नैशविले स्थले एकस्मिन् प्राशासनेतर क्रिश्चियन् प्राथमिकविद्यालये गतदिने गोलिकाप्रहारः दुरापादितः। अत्र 3 बालाः 4 च अन्ये जनाः मृताः। अत्रान्तरे आरक्षिबलेन समं सञ्जाते संघर्षे तावत् कश्चन सन्दिग्धः अपि व्यापादितः। आरक्षिबलेन सूचितं यत् चिकित्सालयस्य अधिकारिणाम् अनुसारं प्रहर्ता 19 वर्षीयः आसीत्। अवधेयं यत् आक्रमणकाले विद्यालये प्रायः 200 छात्राः उपस्थिताः आसन्। घटनास्थले प्रभूतसंख्यायाम् आरक्षिबलं नियोजितमस्ति। अमेरिकीयः राष्ट्रपतिः जो बाइडेन इत्येषः आक्रमणम् आलक्ष्य दुःखं प्रकटितवान्। पीडितपरिवारान् प्रति तेन संवेदना चापि प्रकटिता। यूरोपस्य अल्बेनियायां वर्ल्ड यूथ वेटलिफ्टिंग चैंपियनशिप इति युवभारोत्तोलनप्रतियोगिता अनुवर्तमाना अस्ति। स्पर्धायाः द्वितीये दिने भारतस्य 5 क्रीडकाः 9 पदकानि प्राप्तवन्तः। इत्थं साम्प्रतं यावत् भारतीयक्रीडकाः आहत्य 14 पदकानि विजितवन्तः। चैत्र नवरात्रस्य अद्य 7मं दिनं। जानन्ति एव भवन्तः सप्तम्यां दुर्गा मातुः कालरात्रिस्वरूपस्य पूजनं क्रियते। माता कालरात्रिः एव महायोगीश्वरी, महायोगिनी उत शुभंकरी इत्याख्याभिः अलङ्कृता अस्ति। कथ्यते यत् विधिपूर्वकं पूजां कृतवतां स्वभक्तानां रक्षणं श्रीकालरात्रिः करोति। तेषां भक्तौ प्रातःकालीना पूजा अन्यदिनानामेव समाना भवति, परं रात्रौ काचित् विशिष्टा पूजा अपि भवति। मंदिरेषु एतस्मिन् अवसरे श्रद्धालूनां महान् सम्मर्दः अपि अवलोक्यते। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।